वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमात्मस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च नतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। कृत्प्रत्ययेषु सार्वधातुक कृत् दृष्टम् आर्वधातुक प्रत्ययेषु अपि केचित् प्रत्ययाः दृष्टाः। पूर्वतन कक्षायां कस्य प्रत्ययस्य ज्ञानं वयं प्राप्नुमः स्म। कः विषयः भवतु तस्मिन् तुमुन् विषये? तुमन् प्रत्ययविषये किल? तुमन् प्रत्ययविषये तुमन् प्रत्ययं योजयित्वा धातोः किं रूपम् इति गतवर्गे दृष्टं। केचित् धातोः तुमनन्तरूपाणि वयं दृष्टवन्तः। बहवः धातवः सन्ति, तेभ्यः तुमन् प्रत्ययं योजयित्वा किं रूपं भवति इति पश्यामः। किन्तु बहवः धातवः सन्ति। 200 अधिकं धातवः सन्ति। केचित् विशेषधातवः विशेषरूपाणि अथवा विशेषधातवः, केचित् सामान्यधातवः किमपि तत्र विशेषकार्यं न भवति, सामान्यकार्यमेव अङ्गकार्यमेव, यथा गुणादि अङ्गकार्यं तेन रूपाणि सिद्ध्यन्ति। गतवर्गे कथ इति धातुपर्यन्तं चिन्तयामि तद्वत् दृष्टवन्तः। कथ इति तस्मिन् गणे वर्तते चुरादिगणधातुः, तस्य तुमनन्तरूपं कथयितुम् एतावत् पर्यन्तं दृष्टवन्तः किल? कं धातु कं धातुः भवति। कथं कथयितुं भवति इति राजा पृष्टवान्। चतुरादिगण धातुः कथं घातयति न भवति, कथयति तद्रूपं तद्वत् अत्रापि कथयितुम् एव न तु घातयितुं। मया उक्तं किल, लोपादेशः स्थानिवत् भवति, अतः पदायाः वृद्धिः न भवति। मन्यते किम्? यस् आर् नो? आम् वा न वा? यस्
पदा Yes. वृद्धि अंगकार्यं न भवति लोपादेशः स्थानिवत् भवति अकार which has become lopa will be as though present for preventing angakarya happening before स्थानिवत् आदेशः तो कथा इति अनेकाश् धातुः एव कथ इति अस्मिन् धातौ कति स्वराः सन्ति एकम् कति द्वौ स्वरौ ओ कति क अ थ अ इति द्वौ स्वरौ स्तः द्वौ स्वरौ तेषु कः अनुनासिक स्वरः कः अननुनासिक स्वरः both are ananas अतः एव उक्तं द्वौ स्वरौ उभौ अननुनासिक स्वरौ अदन्त धातवः चुरादिगणे दृश्यन्ते केचित् धातवः अदन्ताः अदन्तः इति अस्ति तत्र चुरादिगणे एकः अन्तर्गणः तत्र ये धातवः उक्ताः ते सर्वे अदन्त धातवः अनेकाश् धातवः तेन सह अदन्ताः एव आदधातुकप्रत्ययेन किं भवति अकारस्य अङ्गस्य यदि धातुः आदधातुकप्रत्यये परे अङ्गस्य अकारस्य लोपः भवति सूत्रमस्ति अतो लोपः तेन अकारस्य लोपं कृत्वा पुनः किं भवति निच् निच् इति आदधातुकप्रत्ययः आदधातुकप्रत्यये परे अङ्गस्य अकारस्य लोपः भवति अतः कच् इति भवति निच् इति आदधातुकप्रत्ययः तेन विशेष अङ्गकार्यं भवति किं तत् उपधायाः वृद्धिः किन्तु अत्र भवति वा न भवति कथं न भवति किमर्थम् यद्यपि अकारस्य लोपः अभवत् उपधावर्णः अकारः तथापि निष्प्रत्ययः उपधा अकारं न पश्यति किं पश्यति अङ्गकार्य निच् प्रत्ययस्य कृते उपधावर्णः अकारः एव यः अकारः लोपः अभवत् तत् निष्प्रत्यये कृते प्रत्यये कृते अस्ति इति अस्ति इति अस्ति इव भवति यद्यपि लोपादेशः यद्यपि नास्ति तथापि अङ्गकार्य अङ्गकार्यं यदा निष्प्रत्ययेन पूर्वं पूर्वं भवति पूर्वस्मिन् कुत्रचित् स्थाने भवति तदर्थं लोपादेशः स्थानिवत् अतः निष्प्रत्यये कृते उपधावर्णः न तु अकारः किन्तु उपधावर्णः तकारः एव तेन उपधायाः वृद्धिः न भवति अतः कत् प्लस् निच् कति एव कति इति नूतन धातुः सिद्ध्यति तेन किं भवति कति अनन्तरं किं करणीयं तुमन् प्रत्ययं योजनीयं तुमन् प्रत्ययं योजयित्वा तुम् प्रत्ययः तुम् प्रत्ययः वदतु प्रत्यय इडागम इडाहं भवति वा न भवति भवति कथं अनेकाश् अनेकाच् अनेकाश् अनेकाश् कति इति धातुः कुत्र वर्तते धातुपटे अस्ति वा न नास्ति कति औपदेशिक धातुः नास्ति किन्तु आतिदेशिक धातुः धातुपाठे के धातवः सन्ति औपदेशिकदातवः औपदेशिकधातवः एव सन्ति ये धातवः पाणिनिमहर्षिणा उक्ताः उपदिष्टाः ते एव सन्ति आदिदेशिक धातोः धातूनां सिद्धिः प्रत्ययस्य योजनेन धातोः भवति औपदेशिकधातुना धातुभ्यः प्रत्यय प्रत्यय प्रत्ययस्य प्रत्ययानां योजनं कृत्वा आदिदेशिक धातवः नूतन धातवः सिद्ध्यन्ति आदिदेशिक धातवः अनेकाच् धातवः भवन्ति धातुः अनेकाच्
वलादि अदधातुकस्य इट्टागमः भवति एव। ततः इट्टागं योजयित्वा इत्थुम् आदधातुक प्रत्ययः न तु कित् गित् अथवा नित्। अतः अङ्गकार्यं भवति एव। गति अन्ते किम् अस्ति? इकार वर्णः तस्य अङ्गकार्यं कृत्वा गते गते इकः स्थाने गुणादेशः भवति गते। अनन्तरं सन्धिकार्यं करणीयम्। अङ्गकार्यात् अनन्तरं सन्धिकार्यमेव, तदेव क्रमः। सन्धिकार्यं कृत्वा कतै कतै प्लस् इतुं कथयितुम् इति रूपम्। तद्वत् एव गणयितुं, गण इति धातुः तद् एतदपि अदन्त धातुः एव। गणयितुं तद्वत् ये धातवः अदन्त अन्तर्गणे चुरादि गणे चुरादिगणस्य अन्तर्गणः अदन्ताः इति वर्तते। तत्र ये धातवः सन्ति तेषां रूपाणि। कद् धातोः कथयितुं, कन् धातोः गणयितुं। कं धातोः कं धातुः कं धातुः प्रायेण कं धातुः निङ् प्रत्ययं कं धातुः निङ् प्रत्ययः भवति। अत्र अस्माभिः दृष्टं यत् नकारः इत्वर्णेन अस्ति। किमर्थम् अस्ति? अङ्गकारि निषेधार्थमस्ति वा? न अत्र नित् वर्णः आत् नित् किमर्थम् अस्ति? आत्मनेपदप्रत्यय से आत्मनेपदप्रत्ययाः एव धातोः भवन्ति। धातुः अथवा धातुः एतावत् वक्तव्यं, वक्तुं शक्यते। धातुः आत्मनेपदी भवति। तदर्थं प्रत्यये नकारः इत् रूपेण अस्ति। रैट्, सिम्पल्, डोण्ट् हाव् ट्रबल् मच्, सिम्पल्। धातुः आत्मनेपदी एव भवति, तदर्थं नित् योजितः अस्ति। नित्वात् अङ्गकार्यं भवति। किम् अङ्गकार्यं? पदायाः दीर्घ वृद्धिः। वृद्धिः एव अङ्गकार्यं, न तु दीर्घत्वं, वृद्धिः। दीर्घः अपि आकारः एव। अत्र दीर्घः दीर्घः अपि आकारः एव। तेन काम् प्लस् इ कामी, कामी इति नूतन धातुः, अनेकाश् धातुः तुमुन् प्रत्ययं योजयित्वा तुमुन् इटागमपि भवति। तेन कामी, कामे सन्धिकार्यं कृत्वा कामै, कामयितुम् इति एकं रूपम्। निङ् प्रत्ययं योजयित्वा कामयितुम् इति रूपम्। निङ् प्रत्ययः विकल्प्यते तर्हि कमितुम् इति रूपम्। इदानीं कम्प् धातुः, कम् धातोः औपदेशिकरूपं न तु कम्। अत्र धातोः कपि इति रूपम्। कपि इति रूपं। कथं कम्प् भवति? धातुः इदित् धातुः, इदित् धातोः नुम् भवति। अतः कपि इदित्वात् नुम् आगमं कृत्वा कन् इति भवति। अनन्तरम् अपदान्तनकारस्य जरिपरे अनुस्वारादेशः। अनुस्वारस्य परे किं भवति? परस्थवर्णः। तेन पुनः कम् इति रूपम्, किल? कम्। अतः कम् इति धातुः कस्मिन् गणे वर्तते? भवादिगणे भवति। अत्र गणस्य चिन्ता नास्ति। किं प्रयोजनं वदतु? कस्मिन् गणे कुत्रचित् अपि भवतु, गणविकरणं न भवति किल? गणविकरणप्रत्ययः धातोः परः न भवति। अतः चिन्ता नास्ति। कपि तुम् प्रत्ययं योजयित्वा कम्पितुं। धातुः सेट् वा निट् वा कथं तदेव तद् ज्ञानम् आवश्यकं। धातुः यद्यपि तुमुन् प्रत्ययः वलादि,
किन्तु धातुः पकारान्तधातुः सेट् वा अनिट् वा तदर्थम् एतत् पृष्ठम् अत्र मञ्जूषा अस्ति किल टेबल् पकारान्तधातुः पश्यतु पकारान्तधातोः मध्ये कम्प् अस्ति वा नास्ति अतः धातुः सेट् अत्र ये धातवः अनन्तधातवः उक्ताः ते अनिट् धातवः अत्र पकारान्तधातोः पकारान्तधातूनां मध्ये कम्प् धातुः न दृश्यते अतः कम्प् धातुः सेट् भवति सेट् वा इतः कृत्वा कम्पितुम् तद्वत् अत्र एतदपि कर्ण इति धातुः कर्ण एतदपि चुरादिगणस्य अदन्त धातुः तेन किं भवति आ इति उपसर्ग आङ् उपसर्गिक कर्ण धातु कर्ण कर्ण प्लस् नेच् अकारस्य लोपः अनन्तरं कर्ण एव भवति अत्र पदावर्णः रेपः एव न तु अकारः अतः अङ्गकार्यं न भवति निष्प्रत्ययेन कर्णी कर्णी तुमुन् योजयित्वा इतुमुन् कर्णी कर्णे कर्णै कर्णै कर्णयितुम् आकर्णयितुम् टु लिसन् आकर्णयितुम् काङ्क्ष् धातुः काङ्क्ष् इति मूर्धन्य शकारान्त धातुः तस्य रूपं काङ्क्षितुम् एतदपि शकारान्त धातूनां मध्ये न दृश्यते दृश्यते वा काङ्क्ष् न अतः सेट् सेट् धातुः प्रत्ययस्य अदतत्वप्रत्ययस्य फलादि अदतत्वप्रत्ययस्य इतः योजयित्वा काङ्क्षितुम् इति रूपम् काश् धातुः प्र उपसर्गिक काश् धातुः काश् शकारान्त धातुः एतदपि सेट् धातुः एव तेन प्रकाशितुम् कुप् धातुः कुप् प्लस् तुमन् कुप् पकारान्त धातुः एतदपि सेट् एव सेट् धातुः पदावर्णः उकारः तुमन् प्रत्ययं योजयित्वा को गुणादेशं कृत्वा को कोपि कोपितुम् कोपितुं न तु कुप्तं कोपितुं कूज् धातुः चकारान्त धातुः एतदपि सेट् धातुः एव तेन कूज् प्लस् इत्थम् अङ्गकार्यं न भवति पदावर्णः तु दीर्घः अङ्गकार्यं भवति वा न भवति ह्रस्वैकः एव गुणादेशः उपधारस्वैकः स्थाने एव अत्र दीर्घः अस्ति अतः पूजितुम् एव रूपम् कृधातुः कृधातुः ऋकारान्त धातुः अजन्त धातुः सेट् वा निट् वा कथं ज्ञातुं शक्यते ऋकारान्त धातुः अनिट् एव कथम् अत्र पश्यतु किमुक्तं फालोइंग अजंत धातुस् आर् से अत्र ऋकारान्त धातवः सन्ति ऋकारान्तः केचित् उकारान्त उकारान्त धातवः ईकारान्त धातवः इकारान्त ऋकारान्त धातवः कति ऋकारान्त धातवः सन्ति अत्र कति द्वौ धातु एव स्तः एकः पृङ् अन्यः तदपि वदन्ति अत्र कृ धातुः नास्ति किल अत्र अस्याम् आवल्यां कृ धातुः दृश्यते वा नास्ति अत्र या आवली अस्ति तत्तु कथं सिद्ध्यति एषा आवली एषा आवली एतया कारिकया एव तत्र उक्तम् अस्ति ऊद् ऊकारान्त ऋकारान्त अन्तैः यौ धातुः तद्वत् ऋक् श्नु शिङ् एते धातवः एव तत्र उक्ताः ये धातवः अत्र उक्ताः अत्र अस्यां कारिकायां ते सेट् भवन्ति
ये धातवः अत्र न उक्ताः अनुक्ताः धातवः शेषाः ते अनिट् भवन्ति किल। उक्ताः सेटः शेषाः शेषाः इत्युक्ते अनुक्ताः ते अनिटः। अनिट् ये उक्ताः ते एव अत्र आवलीरूपेण वर्तते, अत्र दत्तः। अत्र कृ धातुः नास्ति, अत्र कृ धातुः अनिट् धातुः किल। अनिट् धातुः कृ प्लस् तुम् इट्टागमः न भवति, केवलम् अङ्गकार्यमेव भवति, तेन कर्तुम् इति रूपम्। किन्तु कृ धातोः ऋट् रूपं किं, फ्यूचर् टेन्स्। करिष्यति तत्र किं भवति रूपं, कृ प्लस् स्य प्लस् तित्। स्य सार्वधातुकं वा धातुकम्, आदधातुक। लिट् लकारे आदधातुकप्रत्ययः भवति किल। स्य इति आदधातुकप्रत्ययः, वलादि आदधातुकप्रत्ययः, वलादि एव किल, सकारः आदिवर्णः। इट्टः भवति वा, कृ धातुः अनिट् धातुः, स्य वलादि आदधातुकप्रत्ययः, अनिट् वा इट्टागं भवति वा, न भवति। किन्तु रूपं करिष्यति, न तु कृष्यति अथवा कृष्यति इति रूपं नास्ति, करिष्यति एव रूपम्। तत्र कृ धातोः विषये विशेषसूत्रमस्ति। स्य प्रत्ययपरे ऋकारान्तस्य सूत्रमस्ति, तेन इट् आगमः भवति। सूत्रपाठे एकं सूत्रमस्ति, सप्तम अध्यायस्य द्वितीयपादे तत्र तदर्थम् एकं स्य किं सूत्रमिति न स्मरामि, सूत्रमस्ति, तेन इट् आगमः भवति, करिष्यति इति रूपम्। एकनिमिषं, किं सूत्रमिति पश्यामि मम ज्ञानार्थं, किं सूत्रं तत्। स्य इति तत्र अस्ति, स्य तेन भवति परस्मैपदेषु पश्यतु, यद्यपि सूत्रज्ञानं नास्ति अस्माकं, तथापि चिन्ता मास्तु, पश्यतु। एतत् हृत् अनोः स्ये स्ये स्य प्रत्यये परे हृत् अनोः इट् आगमः भवति। एतेन विशेषसूत्रेण कृ धातोः लृट् लकारे इट् आगमः भवति, तेन एव करिष्यति इति रूपम्। धृद्धनोः, धृद्धनोः इत्युक्ते ऋकारान्तधातूनां, तथा हन् धातुः, हन् धातोः ऋकारान्तधातूनां कृ सृ इति धातवः सन्ति किल, धातूनाम् हन् धातोः स्य प्रत्ययस्य लृट् लकारे स्य प्रत्ययः भवति किल, तस्य इट् आगमः भवति इति विशेषसूत्रमस्ति, तेन एव करिष्यति इति रूपं लृट् लकारे। किन्तु अत्र तुम् अस्ति, न तु स्य, अतः इट् आगमः न भवति इति ज्ञातव्यम्।
लृट्लकारे करिष्यति तुमन् प्रत्यय योजयित्वा कर्तुं न तु करितुम् अनन्तरं कृत् धातुः कृत् कृत् प्लस् तुमन् कृत् धातुः कुत्र कस्मिन् गणे अस्ति कृत् कर्तृत्वम् इति रूपम् कृत् इति धातुः रुदादिगणे अपि अस्ति छेदने रुदादिगणे अपि अस्ति छेदने एव तत्र तत्र रुदादिगणधातोः रूपमपि कर्तितुं रुदादिगणधातोः रूपमपि तुमनन्तरूपमपि कर्तितुम् एव तात् कर्तितुं कुत्रापि भवतु तस्य चिन्ता नास्ति कृत् प्लस् इतुं सेट् एव तदेव द्रष्टव्यं तकारान्तधातुः अत्र अस्याम् आवल्याम् अस्ति वा इति द्रष्टव्यम् तकारान्तधातुः कृत् धातुः अत्र टकारान्तधातुः एव नास्ति किल आवल्यां कुत्र अस्ति नास्ति एव अतः सेट् एव कृत् प्लस् इतुं पदायाः पुनः अङ्गकार्यं कर्ति कर्तितुम् इति रूपम् अनन्तरं कृत् धातुः कृत् इति धातुः अस्ति तस्य किं रूपं तुमन् प्रत्ययं योजयित्वा कृत् धातोः तत्र एकं विशेषसूत्रम् अस्ति तत्र कृत् धातोः नकारादेशः कृत् प्लस् तुमन् कर्पितुम् एव भवितव्यं किन्तु कल्पितुम् इति रूपम् कृत् धातुः द्वादिगणे अपि अस्ति कृपा इति बहुषु गणेषु अस्ति भवतु तत्र एकं विशेषसूत्रमस्ति तेन ऋकारस्य कृत् धातोः ऋकारस्य कल् कृपोरोरलः इति सूत्रमस्ति चिन्तयामि अष्टमाध्याये द्वितीयपादे सूत्रम् अस्ति चिन्ता मास्तु कृत् धातोः एतदेव स्मर्तव्यं कृत् धातोः कृपोरोलः इति सूत्रम् इत्युक्ते कृत् धातोः रेपस्य स्थाने लकारः आदेशः भवति कुत्र अस्ति रेपः अत्र कदा रेपः भवति तुमन् प्रत्ययं योजयित्वा वेट् धातुः क्षम्यतां वेट् धातुः इदानीं कृत् धातोः तुमन् प्रत्ययेन धातोः अङ्गकार्यं भवति तत्र कृत् धातोः रेपः भवति किल तस्य रेपस्य स्थाने कृत् धातोः लकार आदेशः भवति इति सूत्रमस्ति नियमः अस्ति तेन कल् इति रूपं योजयित्वा कल्प्तुम् अथवा कल्पितुम् इतहं कृत्वा कल्पितुम् इतहं न कृत्वा अतः कृत् धातुः वेट् धातुः एतदेव स्मर्तव्यं कृत् धातोः रेपस्य स्थाने लकार आदेशः भवति इति विशेषसूत्रं विशेषनियमः अस्ति तेन कल्प् इति रूपं कृत् धातोः कल्पिति कर्पि इति रूपं नास्ति यथा गीतायामपि श्लोकः अस्ति किल द्वितीय अध्याये किं तत् पञ्चदश स्तोत्रं द्वितीय अध्यायस्य ब्रह्मभूयाय कल्पते एतदपि
गीतायामेव अस्ति। किं तत् सेकेण्ड् चाप्टर् 15th श्लोक come to my mind again. There is that is comes negative यंगिन व्यतयन्ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सो तत्त्वाय सह अमृत्वाय अमृतत्वाय कल्पते। कल्पते कथम् अस्ति कल्पते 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 एष एव धातुः कृप् आत्मनेपदी धातुः कृप् प्लस् शप् प्लस् ते शप् प्रत्ययेन कृप् पदायाः रसैकपदायाः अङ्गकार्यं कर् भवति। रेफस्य स्थाने लकारादेशं कृत्वा कल्प कल्पते कल्पते कल्पेते कल्पन्ते इति रूपम् अवगम्यते। कृपया स्मरतु एतत् कृप् धातोः कृप् धातोः रेपस्य स्थाने रेपस्य लः रेपः रो रः रः इत्युक्ते रेपस्य लः इत्युक्ते लकारादेश रेपस्य स्थाने लकारादेश एतदेव सूत्रं कृपोरोरलः मया किं लिखितम् अत्र सूत्रमेव कृपोरोरलः तदेव लिखितम् अत्र विशेषनियमः अस्ति भवतु धातुः सेट् वा निट् वा पश्यतु पकारान्त धातुः अत्र उत्तमः तदर्थमेव चिन्तयामि सूत्रम् अस्ति विशेष सेट् पकारान्त धातु तत्र कृप् अस्ति वा नास्ति नास्ति किन्तु नियमः अस्ति वेट् धातुः तत्र वेट् कृप् धातु धातोः औपदेशिकरूपं किम् औपदेशिकरूपम् एतत् पश्यतु कृप् धातुः मया उक्तं बहुषु गणेषु वर्तते कृप् धातुः भुवादिगणे अपि कृप् धातुः अस्ति चुरादिगणे अपि अस्ति भुवादिगणे अपि तस्य रूपं पश्यतु तस्य रूपद्वयम् अस्ति भुवादिगणे यदि भुवादिगणे धातोः तत्र भुवादिगणे कृपा इति औपदेशिक धातुः अस्ति कृपा तेन कृत् इति एकं कृपु इति ऊदित् धातुः अपि भुवादिगणे अस्ति ऊदित् धातूनां वेट्त्वम् अस्ति ऊदित् धातवः वेट् धातवः तेन कल्पितुम् इति रूपद्वयम् अस्ति किन्तु अत्र कृप इति न तु ऊदित् अतः एकमेव रूपं कल्पितुं न तु कल्तुम् इति द्वितीयरूपं नास्ति। एतौ धातु भुवादिगणे अपि तः एकः कृपु ऊदित् धातुः ऊदित् धातवः सेट् भवन्ति उदितः लिखामः उदितः वेटः क्षम्यतां वेटः अतः इत्तागमः विकल्पेन भवति तेन रूपद्वयम् किन्तु अत्र न तु उदित् धातुः न तु उदित् अस्ति अतः एकमेव रूपं कल्पितुम् एव इदित् धातु क्षम्यताम् इत् सेट् धातु कृष् कृष् इति धातुः चकारान्त धातुः सेट् वा अनिट् वा चकारान्त धातुः अनिट् नास्ति ननिट् नास्ति अत्र न दृश्यते तत्र अस्ति वा अस्ति अनिट्
कृष् अनिट् अस्ति किन्तु तस्यापि विकल्पेन इट् आगमः भवति तदर्थं विशेषसूत्रमस्ति यद्यपि अनिट् धातुः तथापि इट् आगमः विकल्प्यते धातुः दृश विलेखने कृष् धातुः वादिगणे अपि अस्ति तदादिगणे अपि अस्ति भवतु तेन रूपद्वयम् अस्ति कथं रूपद्वयं द्रष्टव्यम् दृश तत्र कृष् धातुः कृष् प्लस् तुमुन् एकनिमिषम् इति तुरादिगणे वर्तते तर्हि तस्य रूपं चिन्तयामि कर्षितुम् इति रूपं कर्षितुं रूपं नास्ति धातुस्य अनिट् एव मया कुत्रचित् दृष्टं कर्षितुम् इति सः एव चिन्तितवान् किन्तु नास्ति कृष् धातुः अनिट् धातुः एव भवतु अत्र आ उपसर्गिक कृष् धातोः रूपम् आपूर्वक आ प्लस् कृष् तुमन् प्रत्ययं योजयित्वा किं रूपम् अङ्गकार्यं कृत्वा अनिट् धातुः इतः न भवति कर्ष्टुम् अनन्तरं किं भवति ष्टुत्वं तेन तुम् कर्ष्टुम् इति रूपम् आकर्ष्टुम् इति एकं रूपम् अन्यरूपम् आकर्ष्टुम् इति रूपम् अङ्गकार्यं कृत्वा आकर्ष्टुम् इति रूपम् किन्तु आक्रष्टुम् इति अपि रूपम् अस्ति तत्र किम् अभवत् कृष् धातुः तुमन् तत्र किम् अभवत् कृ अस्ति किल तत्र कृ तत्र क्र भवति इत्युक्ते तत्र तत्र धातोः ऋकारस्य उपधाऋकारस्य जलादि अकित् प्रत्यये परे जलादि अकित् प्रत्यये परे किं भवति तत्र जलादि अकित् प्रत्यये परे when जलादि अकित् प्रत्यय follows अम् आगमः भवति इति
नियमः अस्ति। पुनः वदामि। अनुदात ऋकारान्त अनुदात ऋकारान्त ऋकार उपद धातोः जलादि अकित् प्रत्यये परे विकल्पेन अर् विकल्पेन यस् विकल्पेन किं भवति अम् आगमः भवति तेन अर् इति रूपम्। पश्यतु अत्र प्रत्ययः अस्ति जलादि प्रत्ययः कित्वा न कित् जलादि अकित् प्रत्यये परे ऋकार धातोः यस्य धातोः उपधावर्णः ऋकारः तस्य स्वरः इति अनुदात्तः धातुपाठे द्रष्टुं शक्यते। स्वरः तत्र उक्तमस्ति। अनुदात्त स्वर अनुदात्त ऋकारस्य स्वरः ऋकारः उपधावर्णः प्रथम अनुदात्त ऋकार उपधा धातोः जलादिकित् प्रत्यये परे तदेव नियमः। प्रथमनियमः अस्ति उपधा ऋकारस्य स्वरः अनुदातः भवितव्यः। द्वितीयः अस्ति जलादि अकित् प्रत्यये परे तत्र अम् आगमः भवति। अम् इति मित् आगमः तस्य अनुबन्ध पुनः अकारः एव भवति। इदानीं ऋ प्लस् अ तेन किं भवति ऋ प्लस् अ यन् सन्ति ऋकार इक् वर्णः अचि परे किं भवति ऋ प्लस् अ ऋकारस्य स्थाने रेप आदेशं कृत्वा रेप प्लस् अ क्रश् इति रूपम् अनन्तरं ष्टुत्वं कृत्वा क्रष्टुम् इति रूपम्। अतः पश्यतु पुनः विस्तारेण लिखामि। अम् आगमः षष्ठाध्याये उक्तः। षष्ठाध्याये धातोः अम् भवति जलादि प्रत्यये परे। उदाहरणार्थं पश्यतु सृष् अस्ति किल सृष् सृष् प्लस् तृच् किं रूपं सृजन्तम् अस्माभिः दृष्टं पूर्वं सृष् प्लस् तृच् सृष्टृ न तु सृष् सृष्टृ सृष् प्लस् तत्र सृष्ट सृष् प्लस् त ष्टुत्वं कृत्वा सृष्ट सृष्ट सृष्टं जगत् इदं जगत् सृष्टं किल सृष्टं जगत् दिस् जगत् क्रियेटेड् त इति वलादि आदधातुक कित् एतदपि वलादि एव किन्तु अकित्। अत्र एकः विशेषनियमः अस्ति यदा सृष् धातोः तथा तद्वत् अन्य उदाहरणमपि ददामि। दृष् धातुः अस्ति दृष् प्लस् ट किं रूपं दृष्ट दृष्ट तत्र शकारस्य षत्वादेशः शकारान्तधातूनां जलादिप्रत्यये परे शकारादेश अनन्तरं ष्टुत्वं कृत्वा दृष्ट दृष्टफलम् अदृष्टफलम् अस्ति किल तृच् प्रत्ययं योजयित्वा तृच् धातोः किं रूपं दृष् प्लस् तृच् दृष्ट तत्र द्रष्टृ इति रूपं कथं सिद्ध्यति तदर्थं नियमः अस्ति यदा सृष् धातोः दृष् धातोः तथा कृ उपदा एतदेव उदाहरणमेव अनुदात स्वर उपधा ऋकार धातूनाम् अपि अम् आगमः भवति जलादिकित् प्रत्यये परे।
अत्र तृच् प्रत्ययः अस्ति। तृच् प्रत्ययः जलादि, जलादि वा न वा? जलादि एव। जल वल प्रत्याहारे अंतर्भवति किल। जलादि प्रत्यय अकित् प्रत्यय अन्य नियमः अपि अस्ति। कित् न भवितव्यः। अकित् प्रत्यय जलादि अकित् प्रत्यय परे किं भवति? तत्र अम् आगमः भवति। अम् आगमः कुत्र भवति? मित्वात्। मित् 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 प्रत्ययः, क्षम्यतां, मित् आगमः। अतः अन्त्य अचः परः भवति। त्रिष् इति धातोः धातौ ऋकारः अच् वर्णः, तस्मात् परः अम् आगमं कृत्वा अम् प्लस् ऋ प्लस् अ सन्धिकार्यं यन् सन्धि सृ प्लस् अ स्र भवति। स्रश् स्रश् प्लस् तृ अनन्तरं ष्टुत्वं कृत्वा स्रष्टृ इति रूपम्। ऋकारान्त शब्दः स्रष्टृ, स्रष्टा, स्रष्टारो, स्रष्टारः, जगत् स्रष्टा ब्रह्मा प्रजापतिः। तद्वदेव दृश् धातोः अपि रूपं। तत्र दृश् प्लस् दृश् जलादि अकित् प्रत्यये परे दृश् धातोः अपि अम् आगमः भवति। तेन दृ प्लस् अ सन्धिकार्यं एन् सन्धि कृत्वा द्र भवति। द्रश् द्रश् प्लस् दृ अनन्तरं षत्वं ष्टुत्वं कृत्वा द्रष्टृ इति रूपं। द्रष्टा द्रष्टारो सियर् द्रष्टृ इति रूपं किल। yes or no Aita? Yes. Follow this. Yes. Yes, Guruji. सृष् धातोः दृश् धातोः तद् सूत्रमस्ति। दृश् स्पेसिफिकली फॉर दृश् सृज सूत्र। सृजि दिशोः जलि अम् अकिति। अनन्तरं सूत्रमस्ति ऋकारान्त, क्षम्यतां, न तु ऋकारान्त, पदाभूत ऋकारान्त अनुदात अनुदात स्वर उपदाभूत ऋकारान्त धातूनां विषये अपि जलादिकित् प्रत्यये परे अम् आगमः भवति। तेन किं भवति? कृ देन् अम् आगमः शकारः प्लस् तृच्। अत्रापि सन्धिं कृत्वा कृ प्लस् अ त्रश् त्रश् प्लस् तृ त्रष्टृ। किन्तु एतत् अत्र विकल्प्यते त्रष्टृ इति रूपम्। अत्र अम् आगमः विकल्प्यते। तेन क्रष्टृ अथवा तुमन् प्रत्ययं तदेव यथा कृतं तुमन् प्रत्ययरूपमपि तथा एव स्रश् प्लस् सृष् तुमन् प्रत्ययं किं रूपं? तुमन् प्रत्ययं योजयित्वा द्रष्टुम् इति रूपं। द्रष्टुम् इति रूपं तद्वदेव दृश् अस्ति, तस्य तुमनन्तरूपं द्रष्टुम्। द्रष्टुमिति रूपम्। तद्वत् अत्रापि दृश् अत्र विकल्प्यते अम् आगमः। अतः रूपद्वयमस्ति। यदि अम् आगमः न भवति तर्हि किं रूपं? क्रश् प्लस् कृष् प्लस् तृच्, कृष् प्लस् तृच् अङ्गकार्यं कृत्वा कर्ष् कर्ष् प्लस् तृ कर्ष्टृ इति रूपम्। अनिट् धातुः कर्ष्टृ। कर्ष्टा कर्ष्टारौ कर्ष्टारः कर्ष्टारं कर्ष्टारौ कर्ष्टॄणि इति रूपम्। अत्र रूपद्वयमस्ति, कर्ष्टृ अथवा कर्ष्टृ। तुमन् रूपमपि एतावदेव रूपद्वयं तुमन् प्रत्ययं योजयित्वा धातोः रूपं किं भवति?
तत्र द्रष्टुम् इति एकं रूपम् तून् प्रत्ययं योजयित्वा अम् आगमः द्रष्टुम् विकल्प्यते अत्र यदि अम् आगमं न भवति तत्र रूपं द्रष्टुम् किल तुमुम् द्रष्टुम् द्रष्टुम् इति रूपद्वयम् द्रष्टुम् इति एकं रूपम् क्रष्टुम् इति एकं रूपं क्रष्टुम् अनन्तरम् अत्र अत्र अङ्गकार्यं भवति कर्ष्टुम् इति कर्ष्ट अन्यरूपम् अवगम्यते अम् आगमेन अम् आगमः अत्र विकल्पेन विधीयते तेन रूपद्वयम् आकर्ष्टुम् अथवा अकर्ष्टुम् अम् आगमः विकल्पः अवगम्यते यस् नो यस् कृत् धातुः कृत् धातुः तस्य रूपं किं कथं कीर्तयितुं भवति धातोः रूपं कृत् धातुः पदावर्णः ऋकारः किल कृत् प्लस तुमन् योजयित्वा इत्वम् हम्म? इत्वम् धातुः सेट् एव भवति सेट् धातुः एव कीर्तयितुम् इति रूपं कृत् धातुः रूपं दृष्ट्वा वक्तुं शक्यते कस्मिन् गणे वर्तते कृत् धातुः कुत्र कस्मिन् इत्वम् गणे will happen. huh? Itvam will happen. What is that? That R will be replaced by E. R will be replaced by E. Yes. By what? How? We saw sometime back when it is Dirgha Ru followed by consonant, it will be. No. It's good. Yes. What is that? Dirgha Rkara. Krut. So, I think I taught you before. Rkaranta dhatoho. Like, for example, उदाहरणार्थं पश्यतु अस्माभिः दृष्टम् एतत् पूर्वम् उदाहरणार्थं पश्यतु कृ धातुः अस्ति कुत्र कस्मिन् गणे तुदादिगणे कृ धातोः लट् रूपं वदतु कोऽपि किं रूपं कृ प्लस् कर कृ कृ कर् कृ प्लस् शा प्लस् ति तिर् अ किं रूपं कर नाट् करोति अत्र अङ्गकार्यं न भवति कथं भवति सार्वधातुक अपि ङित्वद् भवति अङ्गकार्यं भवति न ओहो सॉरी ऋकारान्तधातूनां किं कर्तव्यम् ऋकारान्तधातूनाम् इत् आदेश इकारादेशः भवति ऋकारस्य स्थाने इकारः यदा इकारः भवति तत्र ऋकारस्य स्थाने इकारः रेपः अपि ऋकारेण सह भवति किल whenever un that is whenever rikara is replaced by a un letter then what happens to the un letter repa will be appended to it yata gunasandhi विषये दृष्टं ब्रह्मा प्लस ऋषिः कः सन्धिः आ प्लस ऋ
वदतु ब्रह्मर्ष तत्र किम् अस्ति ब्रह्मर्ष ब्रह्म अ प्लस ऋ चिः अ प्लस ऋ पूर्वपरयोगस्थाने अवर्णात् उत्तरस्य किमस्ति इक् वर्णः पूर्वपरयोगस्थाने कः आदेशः भवति गुणसन्धि के गुणाः गुणवर्णाः वदतु अ हर ए ओ एव किल ओ ये गुण हम्म अ ए ओ एते एते गुणवर्णाः एतेषु एकः एव अत्र आदेशरूपेण भवति कः भवति एतेषु एकः एव गुण अत्र आदेशः भवति गुणवर्णः अ ए ओ अत्र अकारः अस्ति अत्रापि अकारः अस्ति भवतु ऋकारः अस्ति वा अत्र नास्ति किन्तु परवर्णः ऋकारः तयोः स्थाने अतः एतेषु कः सदृशः वर्णः ओकारः न भवति किमर्थं न भवति ओकारः ओष्ट्यवर्णः एकारः अपि न भवति तालव्यः अकारः अस्ति एव अतः पूर्वपरयोः स्थाने अकारः एव गुणवर्णः आदेशरूपेण वर्तते किन्तु ऋकारः अस्ति यदा ऋकारः ऋवर्णः अन् वर्णे यदा ऋकारस्य स्थाने अन्वर्णः आदेशरूपेण भवति अन् इत्युक्ते किम् अ इ उ तत्र तैः सह रेपः अपि भवति तेन अर् इर् उर् भवति अतः अत्र आदेशः अर् तेन रूपं ब्रह्मर्षिः किल तद्वत् अत्रापि ऋकारान्तधातोः इकारः आदेशः भवति अत्र किमपि निमित्तं नास्ति इकारादेशं कृत्वा इकारः तु अन्वर्णः एव अतः रेपः अपि परः भवति किर् इति रूपं गृ कृ किर् भवति तेन किर् प्लस् अ प्लस् ति किरति मुण्डकोपनिषदि अपि क्रियापदमस्ति विकिरतीह सौम्य तत् विकिरतीह सौम्य इति अस्ति किरति वि उपसर्गिक कृ धातु तद्वत् एव गृ धातुः तदपि दृष्टं तत् पुरादिगणे अस्माभिः गृ गृ प्लस् श प्लस् तत् किं भवति गिरति उद्गिरणम् उद्गिरति इति अवगम्यते यस् आर् नो Yes. यस यथा ऋकारान्तधातोः इत् इर् इ इकारादेशः भवति तथा अन्यः सूत्रमपि अस्ति नियमः अस्ति यदि ऋकारः उपधावर्णः यथा अत्र कृत् अस्ति यदि उपधाभूत ऋकारः अस्ति तत्रापि किं भवति ऋकारस्य स्थाने इर् आदेशः भवति तेन किं भवति किर् इति रूपं धातोः रूपं किर् धातोः रूपं किं किर्त् भवति किल किर्त् किर्त् कृत्वा इदानीं किर्त् धातुः कुत्र अस्ति कृत् धातुः चुरादिगणे अतः किं कर्तव्यं निच् निच् योजयित्वा अङ्गकार्यं भवति वा Okay. अन्त्यवर्णः तकारः उपधावर्णः रेपः कथम् अङ्गकार्यं भवति न भवति अङ्गकार्यं न भवति किन्तु अत्र किर् रेपः अस्ति अनन्तरं तकारः अस्ति रेपः यदि धातोः
उपदा रूपेण वर्तते तस्मात् परः हल् हल् वर्णः अलः अस्ति पूर्ववर्णः इक् वर्णः चेत् तस्य इकारस्य स्थाने दीर्घादेश भवति तेन रूपं कीर्त प्लस कीर्ति इति रूपम् एतदपि अस्माभिः दृष्टम् कुत्र ऋभोः पदायाः दीर्घः इकः रेपान्तधातूनाम् अकारान्तधातूनां किं भवति उपधायाः इकः स्थाने दीर्घादेशः भवति इति दृष्टं पूर्वं कृपया सन्धि चिन्तयामि सन्धि चार्ट् अस्ति तत्र पश्यतु अस्ति स्मर्यते किं कथं भवति उदाहरणार्थं यदि न स्मर्यते उदाहरणं वदामि तत्र मया उक्तं गृ धातु किल गृ धातोः रूपं गिरति तत् पश्यतु गृ धातुः अस्ति इदानीं विप् प्रत्ययं योजयित्वा किं रूपं विप् विप् इति कृत् प्रत्ययः तेन किं सिद्ध्यति कृदन्तं प्रातिपदिकं किल कृदन्तं विप् प्रत्ययं योजयित्वा किं रूपं वदतु कोऽपि Same रूपं. नाट् सेम् रूपं ओन्लि किन्तु किं कर्तव्यं पूर्वं ऋकारस्य स्थाने इकारादेशं कृत्वा गिर् भवति गिर् प्लस् क्विप् क्विप् इत्युक्ते जीरो सफिक्स् गिर् एव भवति किल गिर् इति रेपान्तशब्दः रेपान्तः स्त्रीलिङ्गः गिर् शब्दः गिर् इति प्रातिपदिकं गिर् प्लस् सु किं रूपं वदतु गिरः. गीतायाम् अस्ति गिराम् अस्मि एकाक्षरम् ओङ्कारः गीतायां दशम अध्याये अस्ति विभूति योगः गिराम् अस्मि एकाक्षरम् अमाङ्ग् दि वर्ड्स् ऐ एम् द प्रणव गिराम् अस्ति द वर्ड इस् डेरिव्ड फ्रॉम द प्रातिपदिकं गिर् गिर् प्लस् सुप्रत्ययस्य लोपः भवति लोपं कृत्वा गिर् इति अत्र किमस्ति पदं रैट् गिर् इति पदम् अत्र अन्यः विशेषः अपि अस्ति पिबन्ताः धातुत्वं रिमेम्बर् पिबन्ताः प्रत्यय पिबन्ताः विजन्ताः तत् ओके नाट् रिक्वैर्ड धातुत्वं न जहाति that is vipratyanta shabda do not give up its the state do not give up the status of being a dhatu it's a statement is a paribhasha is that pibantaha dhatutvam ataha gir plus su gir iti padasanya api asti dhatu sanya api asti understand dhatu the with anta do not give up its dhatutvam for all it's applicable the statement so therefore the rules which are applicable to dhatu can be applied even for the padam here which enjoys the status of being a dhatu why it is given because now we can say this is a repanta dhatu yes or no repanta dhatu and it is a padam also therefore we can say padanta धातोः पदान्ते किम् अस्ति यस्य धातोः पदस्य रेपः अन्ते अस्ति तस्मात् पूर्वः किम् अस्ति इक् वर्ण इक् इस् द शॉर्ट इक् that becomes दीर्घः
Now we have Yeer. Yeer iti padam. Ante kim asti repaha avasane Yeehi. Yeehi. Girau. Giraha. Giram. Girau. Yeehi. Sorry, Giram. Girau. Giraha. Yeehi. Oh, yeah. Gira. Yeer. Vyam. Yeer. Bihi. Tadvat. Subanta we have seen Gir plus Tadvat. Vyam. तृतीय द्वितीय अथवा तृतीय व्यक्ति तृतीय व्यक्ति द्विवचनं पंचमी चतुर्थी द्विवचनं गिर प्लस व्याम इति असुरनामस्थान प्रत्यये परे प्रातिपदिकस्य का संज्ञा अस्ति पदसंज्ञा धातुसंज्ञा अपि अस्ति अत्र किं भवति धातोः पदसंज्ञा अपि अस्ति यस्य पदान्ते रेफः अस्ति धातोः तस्मात् पूर्वः इक् वर्णः तस्य दीर्घादेशः भवति तेन ईर् प्लस व्याम ईर्भ्याम निरूपम. Understand? We have seen, I think, this Gir Shabda, the context of some Sandhi also. Anyway, understand? All right. Point here. It's not connected to what we are discussing, but something more. We have seen long back of this. But here something interesting is that, again, not connected to this. But just check whether you remember. Gir plus sut, saptami bhagavachana pratyaya. What is the form? Kim rupam varatu. सप्तमी बहुवचन सप्तमी बहुवचन असर्वनामस्थाने प्रत्यय परे प्रातिपदिकस्य पदसंज्ञा. That we must remember. We have seen that before. कीर्षु Girishu. Huh? Oh, sorry. Girishu. कीर्षु Gir. Anantaram अस्य पदसंज्ञा धातुसंज्ञा अस्ति धातोः अन्ते पदस्य अन्ते रेपः धातोः रेपः अन्ते पदस्य अन्ते अस्ति धातोः रेपः यः रेपः सः पदस्य अन्ते अस्ति तस्मात् पूर्ववर्णः इकः तस्य दीर्घादेशः भवति तेन ईर्. Right? ईर् प्लस सुत्. What is the next system? वदतु. रेफा followed by sakar. Wait, padanta repa followed by kar. Followed by sakara, which is a kar varnah, paravarnah. Then Karavasanayo visarjaniyah. very good. Yes. Then Visarjaniyasya saha. Then? So then you will have visarga. Visarga followed by shar. Then you can replace by sakara optionally. Jisu. Right? Etad rupam va, shuddham rupam. doesn't look shuddha. Doesn't look like that. Tatra कीदृशः रेपः एतत् न तु रुरेपः तदर्थमेव विशेषसूत्रम् अस्ति अस्माभिः दृष्टं तदपि. You have forgotten. All these in the context of Sandhi. Once upon a time we must have seen. Karavasana yogo visarjaniyah. That is when kare karvarne pare avasane repasya visargadesha bhavati. Kila? Yes or no? Yes. When followed by kar or avasana, repa will be replaced by Visarga. visarga. Now, Sutra Patam Pashyatu. You will understand, don't worry. Karavasana yogo visarjaniyah. Drishyate va. You see, Sutra asti 15th. Pancha dasha tama sutram asti karavasana yogo. Shodasha sutram kim pashyatu. Roho supi. What is roho? Roho is Shashti Bhakti of Ru. Shashti of Refa. In the 14th sutra, Ro means Pratipadika means Repa. Raha. Raha in the place of Repa, Raha sthane visargadeshaha
iti uktam atra. But here what is said, supi means suprataya savantri. Supi prataye, saptami Bhagavachana prataye pare. Rogho. Rogho means ru repa. This repa is there, fine. Ru repa specifically mentioned. Ru repa when followed by suprataya, then also visarga will come in the place of repa. Right? Why he is saying this when what is said by this sutram is very well accomplished by this sutram? What is the purpose of saying it? This is waste, useless, right? But he says, therefore it cannot be useless. It means Ru repa when followed by sup alone will become repa. Not any other repa will become visargaha. Ru repa when followed by sup. Saptami Bhagavachana Pratye pare ru repasya visarga deshaha. Yadi अन्यः रेपः भवति सुप्रत्यये परे अन्य रेपस्य तस्य विसर्गादेशः विसर्गः भवति न भवति. अत्र गीर् अस्ति. रेपः रुरेपः वा न अतः विसर्गादेशः भवति वा न न भवति. अतः एव तेन रूपं गीर्षु. शत्वम् अपि भवति. कथं शत्वं भवति? आदेश सकारः प्रत्ययसकारः. प्रत्ययसकारस्य पूर्ववर्णः कः? यण्. ऐवन् रलक् एवम् अयौच् अयवरट् अयवरट् रेपः अस्ति किल. अतः शत्वं भवति. तेन गीर्षु इति रूपम्. यण् इत्युक्ते किम्? यण् ईवोन् रलक् एवम् ऐ औच् अयवरट् अस्ति किल. लण् पूर्ववर्णः रेपः. अतः शत्वं भवति गीर्षु इति रूपम्. Understand? Yes. So ro repa alone will followed by supratya will become sarga. Here it is not ro repa, it is repa just come because of this, that is Rukaranta, that is here because of this Rukaranta dhatoho it adeshaha ikaradesha bhavati. It has come because of this. Right? Therefore, now here coming back to you. यदि ऋकारः पूर्ववर्णः उपधावर्णः तथापि ऋकारस्य स्थाने इर् आदेशः भवति एव. इकारादेशः भवति. इकार तु कुत्र भवति? ऋकारस्य स्थाने. अतः रेपः अपि परः भवति इकारस्य. अतः एव इर् आदेशः. ऋकारस्य स्थाने इर् आदेशं कृत्वा किर्त् इति रूपम्. इदानीं किर्त् प्लस् निच्. अत्र कुत्र अस्ति रेपः? उपधावर्णः रेपः. तस्मात् परः किम् अस्ति? अल्. पूर्ववर्णः इकारः. अत्र अन्यसूत्रम् अस्ति. उपधाभूत रेप वकारः अपि. अत्र वकारः नास्ति, रेपवकारो. हल् वर्णे परे इकः स्थाने दीर्घादेशः भवति. इकः स्थाने, please see, understand. Here what happened to this, all these places, repa, which is at the end of a dhatu, and that is happens to be end of the padam. When preceded by ik, the ik letter becomes dirgha. So repa at the end of the padam. But here it is repa not at the end of the padam. Repa when followed by a consonant, repa of the dhatu, and the repa should be upada letter. When followed by a consonant, then the preceding letter to the repa, if it is ik letter, it becomes dirgha. It's a rule. Therefore, kirt plus e, kirti iti, a new dhatu is accomplished. Nutana dhatu sityati. Kirti plus sha plus tit, kirtayati, kirtayantaha, kirtayanti. Kirti plus tuman. With this I will stop.
कीर्तयितुं यथाहं भवति तेन कीर्ति कीर्ते कीर्तयितुं कीर्तै कीर्तयितुम् इति रूपम्. Understand? Okay, what I said, 2 rules. Okay, I'll write in English. Dhatu having repa or vakara also. Vakara is not made here. At the end of a padam, please note. Dhatu having repa vakara at the end of the padam. When a dhatu has repa or vakara at the end of the padam, its preceding it will get what adesha? Dirgha adesha. So Simtripadi is important. You can note Dirgha adesha. Similarly, this is one rule number 1. This is This is for gir example I have given for this. This is number 1. Number 2. Similarly, when a dhatu having what? The repa as the penultimate letter. उपदा When a dhatu as penultimate repa or vakara, not at the end of the padam. Penultimate repa and vakara, and followed by a consonant, followed by a consonant. hal. Then its preceding it also will get same thing, will get dirgha adesha. Understand? Does it make sense? Yes or no? This is the rule we applied for here. This is the rule we applied for gr. Okay. 2 different examples. So I said something which are not connected with, because I cannot say directly this. This also you better to know. Okay. Follow? Guruji, because of ninja also we can say Dirgatam because it's 10th Dirghatam, one. Dirghatam happens, not Dirghatam cannot happen because of nature, only Guna and Vriddhi. Dirghatam is Guna Vriddhi only can happen. Dirghatam, how it will happen? Okay, even if you say Vriddhi, that is because Vriddhi Dirgha is common for Akara. But here where is Akara? Oh, only for Akara. Oh, understood. Akara is because the Dirgha of Akara is A, Vriddhi letter of Akara is A. That is not the case for Ikara. Ikarasya Dirghaha Ikaraha, Vriddhihi Aikaraha. Different. Okay, I'll send these notes. You write your own notes and keep it. Follow, right? Yes, good. This is all for the Repanta, Vakaranta. See, this is we must have seen this. How I say is, we have seen 4th conjugation. Divdhatu. What is it? Latrupam. Please tell. Latrupam. Katham Divyati. Div plus Shan plus Tip. Right? Then Div plus, then should be Divyati only. Why Divyati? Repanta Dhatu, followed by what? A consonant, preceded by a ik letter. Therefore, he becomes Divyati. Similarly, Siv becomes Sivyati. This is also 4th conjugation. Another dhatu, Shtiv dhatu is there. This is also 4th conjugation. Shaptam will not happen here. Special case. Sivyati. All these are 4th conjugation dhatu. Sivyati, Sivyati. What does it happen here? Guruji, here the penultimate is not Repa or Vakara. No, it's not the Repa. This is an example for at the end of the Padam. Here itself another one is there. When a dhatu has Repa at the end, followed by another one for that example. That is I just gave a known example. That is also is that I have not mentioned here, but because it took it for granted, we know it. When Repa, dhatu has Repa, Vakara at the end and followed by, but here it is not a Padam. At the end, I'm not mentioning it as a Padam. At the end, followed by a Hal. Then its preceding will be, it will be Dirghadesha. Understand? First one, 1A by 1 Sutram. Ruvoho Padayaha Dirghaha Ikaha. Second one says Alicha.
Third one says Upadayamcha, 3 sutras. You can call this as 1A, 1B, and this is 2. Here we have Repa at the Upada of the Dhatu. In these 2 cases, Repa at the end of the Dhatu. First one is when followed by a when at the end of the Pada. Here it is followed by a Hal. Here is Repa or Vakara, not at the end, but penultimate. Penultimate means that must be followed by either a vowel or a consonant, but here it is a consonant. Then its preceding ik will be, if at all if ik is there, that will get Dirghadesha. Understand? This is 8 to 79, this is 8 to 80, if I remember 8 to 76, 8 to 77, 8 to 78, I think. 76, 77, 78. Not year of birth, huh? 8th chapter, second section, 76th sutra. You can note this, all this. What I'm saying is, this Divdhatu itself, there we have seen this Dirghatam happening. That's a connection. Okay. Think more. Yes, understand? Yes, Guruji. Okay, very good. Yes. Stop here. Please have this in your notes, write in your own language, keep it. You want this notes, scribblings? Yes, Guruji, please send it. Yes, everything. Scribbling I will send, but I will delete from my side, keep it. Yes. Okay, we'll stop here. So, Ammagama and Dirghatam, Upada, Ika, Dirghatam. Please note these 2 things. Anamagama for special dhatus. This is not Srij, or directly I took by mistake. Srij, right? Srij means to create. How can be Srij? Nobody pointed out that mistake. Srij. Srij only will become Srij, right? This Apavada to Kutvam, right? Srij will become Shakar. Jakara will be replaced by Shakara. Brashya, Brashya, Srija, Mrija, Geja, right? Remember? I took it Yes. directly for granted. I took it as Srij. First we have to do that we are Srij. Okay, that we can do later also. It's not a problem. That we can do always later. It is Jakara, Srij. After that only you can do the Shuttam, whatever it is. Jakara will be replaced by Mudani Shakara, then Shuttam happens. That is so fine. Okay. Ammagama should be done first, and then this to be done. This Srij becomes Shakara. Yes. Please note. We'll stop. Om Purnamadah Purnamidam Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Hari Om Shri Gurubhyo Namaha Hari Om. Dhanyavadaha. Wish you Happy New Year. Thank you. Amen. Dhanyavad, Parabhava. Guruji. Dhanyawada, Guruji.